गोसूक्तम् आगावो अग्मन् उत भद्रमक्रन् सीधन्तु गोष्ठे रणयन्त्वस्मे प्रजावतीः पुरुरूपा इह स्युः इन्द्राय पूर्वीरुषसो दुहानाः इन्द्रो यज्वने प्रणते च शिक्षति उपेद्दधाति न स्वं मुषायति भूयो भूयो रयिमिदस्य वर्धयन् अभिन्ने किल्ले निदधाति देवयुं न ता नशन्ति न दभाति तस्करः नैना अमित्रो व्यतिराधधर्षति देवागिश्च याभिर्यजते दधाति च जोगित्ताभिः स च ते गोपतिः सह न ता अर्वा रेणुककाटो अश्नुते न सग्स्कृतत्र मुपयन्ति ता अभि उरुगायमभयन्तस्य ता अनु गावो मर्त्यस्य विचरन्ति यज्वनः गावो भगो गाव इन्द्रो मे अच्छात् गावः सोमस्य प्रथमस्य भक्षः इमाया गावः स जना स इन्द्रः इच्छामि धृता मनसा चिदिन्द्रं योऽयं गावो मेदयता कृशञ्चित् अश्लीलञ्चित् कृणुता सुप्रतीकं भद्रं गृहं कृणुत भद्रवाचः बृहद्वो वजमुच्यते सभासु प्रजावती सूयवसगुं रिषन्तीः शुद्धा अपस्सु प्रपाणे पिबन्तीः मावस्तेन ईशतमागशगुंसः परिवोहेति रुद्रस्य वृञ्जात् उपेदमुपपर्चनम् आसुगोषुपपृच्छ्यताम् उपर्षभस्य रेतसि उपेन्द्र तव वीर्ये